ॐ भूः वाराही देवतामावाहयामि। ॐ भुवः वाराही देवतामावाहयामि। ॐ सुवः वाराही देवतामावाहयामि। ॐ सुवः वाराही देवतामावाहयामि। ॐ भूर्भुवस्सुवः वाराही देवतामावाहयामि। स्थापयामि पूजयामि ध्यायामि ध्यानं समर्पयामि। आवाहयामि नवरत्नखचितसिंहासनं समर्पयामि। तां हग्नवर्णान्तपदा ज्वलन्तीं वैरोचनीं कर्मफले तुष्टां दुर्गां देवीं चरणमहं प्रपद्ये सुतरसुतरसे नमः। अश्वपूर्वां हृतमध्यामस्तिनाथ प्रबोधिनीं श्रियं देवे वहेशेर्मा देवी जयतः तां स्वप्नामिरण्यप्राकारामार्जाञ्जलन्तीं तृप्तां तर्पयन्ति पद्मे सदां पद्मवर्णां त्वामिह पक्वये श्रिया। मातृकी पंचमुखी सावित्री विज्ञान संधात्री श्री महागायत्री। मंगलाहारति दे श्री महालक्ष्मी की महिमेरे मा जननी श्री देवदेवी की। वेदो लक्ष्मीर्मनपगामिनी यस्यामिरण्यं प्रभूतं गावो दास्योऽश्वान् विन्देयं पुरजानः। वाराहि देवताभ्यो नमः। कल्पवृक्षदेवताभ्यो नमः। पुष्पोदकस्नानं समर्पयामि। य एवं सुवर्णशिरण्यस्य जन्मवेद सुवर्णहात्मना भवति। सुवर्णोदकरत्नोदकनवरत्नोदकस्नानं समर्पयामि। ॐ पद्मप्रिये पद्मिनि पद्महस्ते पद्मालये पद्मदलाय साक्षीं विश्वप्रिये विश्वमनोनुकूले त्वत्पादपद्मं महि सन्निधत्स्वां। विश्वेश्वर्ये नमः। सङ्गिन्ये नमः। चक्रिण्ये नमः। खड्गशूलगदास्ताय नमः। मूसलधारण्ये नमः। आलासकादिसमायुक्ताय नमः। भक्तानहमविप्रदाय नमः। इष्टार्थदायिन्ये नमः। घोराय नमः। महाघोराय नमः। महाघोरण्ये नमः। महामायाय नमः। वार्ताल्ये नमः। जगदीश्वर्ये नमः। अन्धयान्दिन्ये नमः। रुण्डरुण्डिन्ये नमः। जम्भे जम्बिन्ये नमः। मोहे मोहिन्ये नमः। स्तंभे स्तंभिन्ये नमः। देवीस्मै नमः। शत्रुनाशिन्ये नमः। हस्तपुञ्जाय नमः। चतुर्हस्ताय नमः। उन्नतभैरवागस्ताय नमः। कपिलालोचनाय नमः। पञ्चम्ये नमः। लोकेशे नमः। नीलमणिप्रभाय नमः। अञ्जनाथप्रतीकाशिन्ये नमः। सिंहरूढाय नमः। त्रिलोकजाय नमः। श्यामालये नमः। परामाय नमः। ईशानाय नमः। नीलाय नमः। इन्धिवरसन्निवाय नमः। कनस्थानतमोपेताय नमः। कपिलाय नमः। कलात्मिकाय नमः। अंबिकाय नमः। जगद्धारणे नमः। भक्तोपद्रवनाजिन्ये नमः। सवर्णे नमः। निष्कलाय नमः। विद्याय नमः। नित्याय नमः। विश्वशङ्करिणे नमः। महारूपिण्ये नमः। महेश्वरे नमः। महेन्द्रिताय नमः। विश्वव्यापिणे नमः। देवी नमः। पशूनां भयारण्ये नमः। कालिकाय नमः। भयदायिन्ये नमः। बलिमांसमहाप्रियाय नमः। जयभैरव्ये नमः। कृष्णाङ्गाय नमः। परमेश्वर्यवल्लभाय नमः। नुदाय नमः। स्तुत्यै नमः। सुरेश्वराय नमः। ब्रह्मादिवरदाय नमः। सुरोपिण्ये नमः। सुरानामाय प्रदाय नमः। वराहदेहसम्भूताय नमः। श्रोणीवरालसे नमः। क्रोधिन्ये नमः। नीलस्य नमः। शुभदाय नमः। शुभवारण्ये नमः। शत्रुणा वाक्सम्भनकारणे नमः। कटिसम्भनकारणे नमः। मत्स्यसम्भनकारणे नमः। शाकसम्भनकारणे नमः। मूकसम्भिन्ने नमः। जिह्वासम्भिन्ने नमः। दुष्टानां। प्राणिग्रहकारिणे नमः शिष्टानुग्रहकारिणे नमः सर्वशत्रुक्षयकराय नमः शत्रुनारायणधारिणे नमः शत्रुविद्वेषकारिणे नमः भैरविप्रियाय नमः मन्त्रात्मिकाय नमः यन्त्ररूपिण्ये नमः तन्त्ररूपिण्ये नमः पीडात्मिकाय नमः देवदेवी नमः श्रेयसकारिणे नमः चिन्तार्थप्रदायिने नमः भक्तलक्ष्मीविनायकाय नमः सम्पत्प्रदाय नमः सौख्यकारिणे नमः बाहुवाराय नमः स्वप्नवाराय नमः नमो भगवते नमः ईश्वर्ये नमः सर्वराध्ये नमः सर्वमयाय नमः सर्वलोकात्मिकाय नमः महिषानाशिने नमः बृहद्वाराही नमः नित्यदेवताय नमः नित्यमङ्गलाय नमः नित्यवैभवाय नमः सर्वोपद्रविमुक्ताय नमः राजराजेश्वरे नमः उमाय नमः शिवपूजिताय नमः तत्पराय नमः पराशक्त्याय नमः भक्तकल्पदाय नमः ज्ञाननिरूपाय नमः ब्रह्मविष्णुदेवात्मिकाय नमः शिवाय नमः भक्तिगम्याय नमः भक्तिवश्याय नमः नादबिन्दुकलातीताय नमः सर्वोपद्रनिवारणाय नमः सर्वसत्स्वरूपिणे नमः सर्वशक्तिमयाय नमः महाबुद्ध्यै नमः महासिद्ध्यै नमः सद्गुणिधारिणे नमः अमृताय प्रदाय नमः हर्ये नमः वसप्रदाय नमः कलावत्यै नमः कीर्तवर्धिने नमः कृतितागुणात्म्ये नमः चिदानन्दाय नमः चिदाधरणे नमः चिदाकारे नमः चिदामये नमः चैतन्यरूपिणे नमः चैतन्यवर्धिने नमः यज्ञरूपिणे नमः यज्ञफलप्रदाय नमः तापत्रयनिवासिने नमः श्रेष्ठाय नमः श्रेताय नमः निरञ्जनाय नमः दीनावत्साय नमः धियापूर्णे नमः तमोनिष्ठाय नमः गुणात्मिकाय नमः विष्णुवर्धनमर्दिने नमः तीर्थरूपिणे नमः प्रमोददायिने नमः भवबन्धिवरण्ये नमः भगवत्यै नमः हयपरसौभाग्ये नमः आश्रितवत्सलाय नमः महावत्सलाय नमः मनोमाय नमः सकलाभीष्टप्रदाय नमः नित्यमङ्गलरूपिणे नमः नित्योत्सवाय नमः श्रीकनका परमेश्वर्य नमः कन्यका परमेश्वर देवता स्तोत्र पूजां समर्पयामि। ಪ್ರತಿ ಮನೆಯ ದೀಪದಲ್ಲಿ ನೆಲೆಸಿರುವವಳೇ ಬೇಡಿ ಬಂದ ಭಕ್ತರನ್ನು ಪೊರೆವವಳೇ. ಧಿಮಿ ಧಿಮಿ ಧಿಂದಿಮಿ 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 ದುಂದುಭಿನಾದ ಸಂಪೂರ್ಣಮಯೇ ಗುಮ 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 ಗುಂಗುಮ ಗುಂಗುಮ ಶಂಖನಿನಾದ ಸುವಾದ್ಯನುತೆ ವೇದ ಪುರಾಣ ಇತಿಹಾಸ ಪೂಜಿತೆ ವೈದಿಕ ಮಾರ್ಗ ಪ್ರದರ್ಶಯುತೆ ಜಯ ಜಯ ಹೇ ಮಧುಸೂದನ ಕಾಮಿನಿ ಶ್ರೀಧನ ಲಕ್ಷ್ಮೀ ಪಾಲಯ ಮಾಂ ವಿದ್ಯಾಲಕ್ಷ್ಮೀ ಪಾಲಯ ಮಾಂ ಸಂತಾನಲಕ್ಷ್ಮೀ ಪಾಲಯ ಮಾಂ. भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। तस्मै दशमगं होत प्रत्यश्नोत् सदजहोदा भवतु दजहोदो हवै नामैजः तं वायेदं दजहोदगुं सन्धा दजहोत जादग्यदा परोक्षेण परोक्यप्रियाय वै देवाः आत्मन्नात्मन्नित्या मन्त्रयदा तस्मै षष्ठभगं होत प्रत्यश्नोत् तदष्टहोदा भवद अष्टहोदा वै नामैजः तं वाहेदम् अष्टहोदकं सन्धा अष्टहोदाधारक्यदा परोक्षेण परोक्षप्रियाय वै देवाः आत्मन्नात्मन्नित्या मन्त्रयदा तस्मै सप्तमगं होत प्रत्यश्नोत् स सप्तहोदा भवतु सप्तहोदा वै नामैजः तं वाहेदं सप्तहोदकं सन्धा सप्तहोदा जाचक्यदा परोक्षेण परोक्षप्रियाय वै देवाः आत्मन्नात्मन्नित्या मन्त्रयदा तस्मै षष्ठमगं होत प्रत्यश्नोत् षड्ढोतो भवतु षड्ढोतो हवै नामैजः तं वायेदं षड्ढोदकं सन्धा षड्ढोत जाचक्यदा परोक्षेण। परोक्यप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयदा तस्मै पञ्चमगं होत प्रत्यश्नोतु स पञ्चहोदो भवतु पञ्चहोदो हवै नामैजः तं वा एतं पञ्चहोदकं सन्धां पञ्चहोद चाचक्यत परोक्येण परोक्यप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयदा तस्मै चतुर्थकं होत प्रत्यश्नोतु स चतुर्होदो भवतु चतुर्होदो हवै नामैजः तं वा एतं चतुर्होदकं सन्धां चतुर्होद चाचक्यते परोक्येण परोक्यप्रियाय वहि देवाः आत्मन्नात्मन्नित्यामन्त्रयदा तमब्रवीत् तं वा भेदतिष्ठकं होत प्रत्यशौचैः सहीनानाख्यातारहिते तस्मै देवानागं चतुर्होतारीत्याचक्यते मेधिष्ठो ब्रह्मणो भवति य एवं वेद साङ्ग्रहण्येष्ट्याहिजते इमां जनतागं सङ्गृह्णानीति द्वादशारग्निरचना भवति द्वादशमादा संवत्सरः संवत्सरमेवावरुन्धे मौञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्ध्वमेवावरुन्धे चित्तानक्षत्रं भवति चित्रं वा एतत्कर्म यदसंहेदसमृद्ध्यैः जातभेदते तनवामदो मम राधेयतो नतः देवेदः सानापरदुर्गानि विश्वानावे वदन्तं धृदाधिग्निः तामग्निवर्णां तपता ज्वलन्तीं भैरोजनीं कर्मफलदुष्टां दुर्गां देवीगं शरणमहं प्रपद्ये सुतरसितरसे नमः। वाराहि देवतपादारविन्दके गोविन्द कल्पवृक्षदेवतपादारविन्दके गोविन्द अखिलाण्डकोटि ब्रह्माण्ड नायके वासवी कनिका परमेश्वर देवतपादारविन्दके गोविन्द हर नमः पार्वतीपतये शम्भो शङ्कर महादेव। ॐ पश्यति पुत्रं पश्यति पौत्रां प्रप्रदया पशुपर्वतने ध्यायति अस्यैवं विदजाग्निहोत्रं जिह्वति याहुतेन एवं वेद। हिरण्यपात्रं मधो पूर्णं ददाति मधुव्योतानीति एकदा ब्रह्मणमुपहरति एकदेव यजमानायस्तेजो दधाति साङ्ग्रहण्येष्ट्याह्यते इमां जनतागं सङ्गृह्णानीति द्वादशारत्ने रचना भवति द्वादशमादा संवत्सरः संवत्सरमेवावरुन्धे महोञ्जी भवति ऊर्ध्वै मुञ्जाः ऊर्ध्वमेवावरुन्धे चित्तानक्षत्रं भवति चित्रं वा एतत्कर्म यथा संहेतसमृद्ध्यैः हिरण्यपात्रं मधो पूर्णं ददाति मधुव्योतानीति एकदा ब्रह्मणमुपहरति एकदेव यजमानायस्तेजो दधाति पश्यति पुत्रं पश्यति पौत्रां प्रप्रदया पशुपर्वतने ध्यायते अस्यैवं विदजाग्निहोत्रं जिह्वते याहुतेन एवं वेद। अखिलाण्डकोटि ब्रह्माण्ड नायके वासवी कनिका परमेश्वरदेवताभ्यो नमः महागणपति देवताभ्यो नमः वाराहि देवताभ्यो नमः दिवमहालक्ष्मी देवताभ्यो नमः काल्पवृक्षदेवताभ्यो नमः घृतवर्ति कर्पूर महामङ्गल आनन्द नीराजनं दर्शयामि नीराजनानन्तरं मध्याचमनीयं समर्पयामि आचमनानन्तरं पारिमलपत्रपुष्पाणिं समर्पयामि। ಅರಿಶಿನ ಕುಂಕುಮ ಶೋಭಿತ ಲಕುಮಿ ಅಭಯವ ನೀಡುವಳು ತುಪ್ಪದ ದೀಪವ ತಪ್ಪದೆ ಬೆಳಗಲು ಹರುಷವ ನೀಡುವಳು ಕಳಸ ಕನ್ನಡಿ ಎದುರಿಗೆ ತಂದರೆ ಲಕ್ಷ್ಮೀ ಒಲಿಯುವಳು ನಿರ್ಮಲ ಚಿತ್ತದಿ ನಿತ್ಯವು ಭಜಿಸಿರಿ ಲಕ್ಷ್ಮೀ ಹರಸುವಳು.